महाष्टादशपीठगे भूमिनीलादिसंसेव्ये स्वामि चित्तानुवर्तिनि पद्मे पद्मालयेन कुम्भाभिषेचिते इन्दिरेन्दिराभाक्षी क्षीरसागरकन्यके भार्गवी त्वं स्वतन्त्रेच्छा वशीकृतजगत्पतिः मङ्गलम् मङ्गलानां त्वं देवतानां च देवता त्वमुत्तमोत्तमानां च त्वं श्रेयः परमामृतम् धनधान्याभिवृद्धिश्च सार्वभौमसुखोच्छ्रया आन्दोलिकादिसौभाग्यम् मत्ते भाति महोदयः पुत्रपौत्राभिवृद्धिश्च विद्याभोगबलादिकम् आयुरारोग्यसम्पत्तिरष्टैश्वर्यम् त्वमेव हि परमेश विभूतिश्च सूक्ष्मात् सूक्ष्मतरा गतिः सदयापाङ्गसन्दत्त ब्रह्मेन्द्रादिपदस्थितिः अव्याहतमहाभाग्यम् त्वमेवाक्षोभ्यविक्रमाः समन्वयश्च वेदानाम् अविरोधस्त्वमेव हि निःश्रेयसपदप्राप्तिसाधनम् फलमेव च श्रीमन्त्रराजराज्ञी च श्रीविद्याक्षेमकारिणी श्रीं बीजजपसन्तुष्टा ऐं ह्रीं श्रीं बीजपालिका प्रपत्तिमार्गसुलभा विष्णुप्रथमकिङ्करी क्लीङ्कारार्थसवित्री च सौमङ्गल्याधिदेवता श्रीषोडशाक्षरी विद्या श्रीयन्त्रपुरवासिनी सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते पुनः पुनर्नमस्तेऽस्तु साष्टाङ्गमयुतम् पुनः सनत्कुमार उवाच एवम् स्तुता महालक्ष्मीर्ब्रह्मरुद्रादिभिः सुरैः नमद्भिरार्तैर्दीनैश्च निःस्वत्वैर्भोगवर्जितैः ज्येष्ठाजुष्टैश्च निःश्रेकैः संसारास्वपरायणैः विष्णुपत्नी ददौ तेषाम् दर्शनम् दृष्टितर्पणम् शरत्पूर्णेन्दुकोट्याभधवलापाङ्गवीक्षणैः सर्वान् सत्त्वसमाविष्टान्